ओम नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। कठोपनिषदि वयं द्वितीयवल्यां 12 श्लोकस्य पठनं कुर्वन्तः स्मः। तं दुर्दर्शं गूढम् अनुप्रविष्टं गुहाहितं गह्वरेष्ठं पुराणम् अध्यात्मयोगाधिगमेन देवं मत्वा धीरो हर्षशोकौ जहाति। अत्र श्लोकानां पदस्य विवरणसमये एकः शब्दः अस्ति गूढं। गूढः इत्यस्य अर्थः प्राकृतविषयविज्ञानैः प्रच्छन्नः। प्राकृतविषयविज्ञानानि एतस्य ज्ञानस्य आवरणं कुर्वन्ति। प्राकृतविषयविज्ञानैः प्रच्छन्नम्। बहुविधानि ज्ञानानि अस्माकं भवन्ति। बुद्धिम् उपयुज्य वयम् एतानि सर्वाणि सम्पादितवन्तः खलु। तत्सर्वं तत्र आत्मस्वरूपे एकमेकम् आवरणम् इव तिष्ठति। हृदयग्रन्थिः इति वदन्ति। सर्वस्मिन् विषये वयम् अस्माकं बुद्धेः व्यापारं कुर्मः। चलनमेव तदेव अज्ञानम्। अन्यत् किमपि न, विषयज्ञानमेव अज्ञानं भवति, आवरणं भवति। बहूनि सन्ति इति चिन्तयामः, बहूनि सन्ति इति वदामः। एतत् सर्वं प्राकृतविषयसम्बद्धं। सर्वं विद्यमानस्य सद्वस्तुनः आवरणं कारयित्वा नृत्यं कुर्वन्ति। अन्तः पश्यति चेत् एकम् आर्केस्ट्रा एव भवति, पाप् म्यूसिक् एव चलति। तदेव वयं नेत्रस्य निमीलनं कुर्मः चेत् ततोपि उत्तमं नेत्र उद्घाटनम् इति कदाचित् अस्माकं मनसि भवति। डान्सिङ्ग् थाट्स् तत् ज्ञानस्य आवरणं करोति। तत्सर्वं यदा मन्दं विश्रान्तं भवति तदर्थमेव समयः स्वीक्रियते। संस्कारैः ज्ञानविचारैः अस्माभिः क्रियमाणैः योग साधनैः जपेन वा ध्यानेन वा कर्मयोगेन वा वयं कुत्र प्राप्नुमः इत्युक्ते यथा अस्माकं चित्तं विश्रान्तं स्यात् तथा साहाय्यं करोति। तेन विचारान् अतीत्य विद्यमानं सद्वस्तु द्रष्टुं शक्यते। नो चेदपि द्रष्टुं शक्यते। कदा इत्युक्ते एकस्य विचारस्य अन्यस्य विचारस्य मध्ये एकं ग्याप् अस्ति। एकचिन्तनस्य अन्यचिन्तनस्य मध्ये वयं किं कुर्मः, चिन्तनानि एव पश्यामः। क्रमशः प्रवहन्ति चिन्तनानि एव वयं पश्यामः। तयोः चिन्तनयोः मध्ये किमस्ति वदन्ति स्वापप्रबोधयोः सन्धौ। निद्रायाः जागरणस्य मध्ये किम् अस्ति? वयं यदा निद्रां कृत्वा उत्तिष्ठामः, इदानीं वयं एकघण्टा रिवैण्ड् कृत्वा पश्यामः चेत् निद्रां कृत्वा यदा वयम् उत्तिष्ठामः उत्थानसमये जागरणात् सम्पूर्ण जागरणात् पूर्वं काचित् दशा अस्ति। तां दशां पश्यतु। तदेव इडै वेळि इति वदन्ति।
तत्र यः दृश्यते सः एव इडयन्, कृष्णः तत्रैव दृश्यते। तत् गैप् मध्ये अखंड रूपेण विद्यमानस्य वस्तुनः दर्शनं करणीयम्। यथा एकस्य मेघस्य अन्य मेघस्य मध्ये आकाशः दृश्यते, एवं एकविचारस्य अपरविचारस्य मध्ये सा चित् अस्ति। तस्य उपरि एव यथा स्क्रीन् उपरि चित्राणि इव थाट्स् अपि गच्छन्ति सन्ति। वयं चिन्तनानि एव पश्यामः इत्यतः तत् गैप् अस्माकं श्रद्धायां, तद् अन्तरम् अस्माकं श्रद्धायां न भवति। सा चित् द्वयोः चिन्तनयोः मध्ये कलङ्करहिततया प्रकाशते। हिन्द्याम् एका कहावत्, एका उक्ति अस्ति, सब वृत्ति है गोपिका, साक्षी कृष्ण स्वरूप, आपस में झलकत ये है रास अनूप। एतदेव रासक्रीडा। रासक्रीडा नाम एषा एव। एक गोपिकायाः अन्य गोपिकायाः मध्ये कृष्णः दृश्यते। अंगनाम अंगनाम अंतरे माधवः, द्वयोः वृत्त्योः मध्ये। अतः तद् प्राकृत विज्ञान विषय विज्ञानमपि कदाचित् अवरोधाय न भवति। आवश्यकं चेत् तेषां चिन्तनानां मध्ये द्रष्टुं शक्यते। किञ्चित् कष्टम् अनुभूयते इत्यतः चित्तवृत्तिनिरोधः। चित्तवृत्तिं निरुध्य निश्चलतत्त्वम् आनीय निश्चलतत्त्वे जीवन्मुक्तिः इति तत्र स्वरूपे अवस्थातव्यं भवति। चित्तवृत्तयः न भवन्ति चेत् वयं कथं भवामः इति विचारः भवति मनसि। एतत् ऐ अहम्, एतदेक चित्तवृत्तिः। अहम् इति एकः विचारः एव, थाट् एव। सः विचारः यदि शान्तः भवति, वस्तुतः सः विचारः अन्ते एव शान्तः भवति। सर्वे विचाराः यदा उपशान्ताः भवन्ति तदा अहम् इति विचारः अपि शान्तः भवति। डैरेक्ट्लि अथवा एवमपि प्रयत्नं कर्तुं शक्यते, साक्षात् यदि साध्यम्। एषा अहम् इति वृत्तिः कुतः उदेति इति ज्ञातुं शक्यते चेत् सः अहं विचारः इतरान् सर्वान् विचारान् स्वस्मिन् विलोप्य स्वयमपि हृदये लयमेति। इतरान् सर्वान् विचारान् अपि स्वस्मिन् गोपयित्वा एषः विचारः हृदये लयं प्राप्नोति। लय समये वदति नान् उदियादुள்ள निலை நாம் அதுவாய் உள்ள நிலை। अत्र रमण भगवान् अदुवाई इत्येव पदप्रयोगं करोति। ब्रह्मरूपेण आत्मरूपेण इति सर्वम् अनुक्त्वा तद्रूपेण इति उक्तवान्। நான் உதிக்கும் ஸ்தானமதை நாடாமல் நான் அதுவாம் அந்நிலையில் நிற்பது எவன்? நான் அதுवाय तत्स्वरूपतया भवितव्यम् इत्युक्ते अहम् इति यत्र उदेति तत् हृदयस्थानं वीक्ष्य विकल्परहित स्वरूप स्थितिम् अवलोक्य तदेव मम स्वरूपम् इति सा तन्मयता, तदाकार वृत्तिः, तदेव अहम् इति प्रत्यभिज्ञा, रेकग्निशन, सा प्रत्यभिज्ञा प्राप्ता चेत् पुनः चिन्तनानि उदितानि चेदपि अहं तदेव इति अनुभूतेः रसः अस्य पृष्ठतः स्थिरं भवति। अन्ये व्यवहाराः क्रियन्ते चेदपि अहं तत् स्वरूपकः इति प्रत्यभिज्ञायाः तत् वास्तविकं स्वरूपं स्मरणं एतं त्यक्त्वा न गच्छति एव। तद् सर्वदा पृष्ठतः भवति। यथा गीतगान समये, कर्णाटक संगीत समये पृष्ठतः
श्रुतिः भवति रागेषु परिवर्तितेषु तालेषु परिवर्तमानेषु सत्स्वपि यथा सा श्रुतिः सर्वदा पृष्ठतः तिष्ठति तथा एषा स्वरूपस्थितिः सर्वदा पृष्ठतः भवति। अतः एतम् अध्यात्मयोगं श्रुति एव विधत्ते। अध्यात्मयोगः कः इत्युक्ते यदेव अस्मिन् श्लोके एक पदमस्ति अध्यात्मयोगाधिगमेन। अध्यात्मयोगः कः इत्युक्ते अहं वृत्तिः अनुदिता सति अहं तत्स्वरूपमेव इति तादात्म्यप्राप्तिस्थितिः। अतः हृदय गुहा सा एव। अहं यत्र गत्वा लयं प्राप्नोति तत् स्थानमेव गुहा। एकां गुहां गत्वा कोऽपि लीनः भवति चेत् यथा ज्ञातुं न शक्यते तथा एषा अहं वृत्तिः यत्र गत्वा प्रविश्य लयं प्राप्नोति तत् द्वारं सुशिरं गुहा इति उच्यते। सुशिरमेव गुहा। श्रुति अपि वदति खलु तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं। नारायण सूक्ते तस्य अन्ते एकं सुशिरमस्ति तस्मिन् सर्वं प्रतिष्ठितं। सर्वम् इत्युक्ते समग्रः प्रपञ्चः तत्र प्रतिष्ठितः अस्ति। तत्र गत्वा पश्यति चेत् सः अग्निः अस्ति। तस्य मध्ये महान् अग्निर्विश्वार्चिर्विश्वतो मुखः। अस्य अग्नेः स्फुलिङ्गः स्फूर्तिः एव समग्रः प्रपञ्चः। सः अग्निः कः? चिदग्निः। तस्य अग्नेः स्फूर्तिः स्फुलिङ्गं सर्वं विश्वार्चिः। विश्वं तस्य अर्चिः। सः अग्निः अंतर्यामी। अंतर्यामिनः अर्ची एव संपूर्णं विश्वम्। अंतर्यामिनः आत्मस्वरूपस्य अर्चिः एव प्रपञ्चः। तस्य नाळाः एव प्रपञ्चरूपेण ब्रह्माण्डरूपेण बहुविध क्षीराब्धिरूपेण मिल्की वे इति वदामः। मिल्की वे रूपेण दृश्यमानं सर्वमपि एतदेव। तस्य सर्वस्य सोर्स अत्र अस्ति। तत्र गत्वा अन्वेषणं विना साइंस किं करोति? बहिः सर्वत्र गत्वा अन्वेषणं करोति। वयं सर्वेपि तादृशमेव अन्वेषणं कुर्मः। इदानीं वदन्ति एतस्य प्रपञ्चस्य एक्सपेन्शन् भवति, एक्सपेण्डिङ्ग् इति वदन्ति, यूनिवर्स् एक्सपेण्ड् भवति इति वदन्ति। अथवा इदानीं वदन्ति एतत् गाड् पार्टिकल् अन्वेषणं कुर्मः। ईश्वर वस्तु किञ्चित् अस्ति लोके तस्य अन्वेषणम्। एवं सर्वम् उक्त्वा बहिः अन्वेषणं करोति विज्ञानं। श्रुति वदति भवान् यत्किञ्चित् करोतु, सम्पूर्णम् आकाशमपि भवान् यदा वयं प्रातःकाले निद्रानन्तरम् उत्थाय अस्माकं कटं पुटीकुर्मः तद्वत् चर्मवत् आकाशं वेष्टयिष्यन्ति मानवाः। यदा चर्मवद् आकाशं वेष्टयिष्यन्ति मानवाः तदा देवम् अविज्ञाय दुःखस्य अन्तो भविष्यति। तदपि भवान् कदाचित् कर्तुं शक्नोति, किन्तु भवतः दुःखस्य अन्तः कदापि न भवति। दुःखस्य समाप्तिः भवेत् इत्युक्ते भवता देवः ज्ञातव्यः। अतः सा अंतर्यामी विज्ञान विद्या सूक्ष्म रूपेण विद्यमानस्य तस्य सुशिरस्य नाम गुहा इति वदति श्रुतिः। गुहायां विद्यमानः एव गुहेशः। सुब्रह्मण्य स्वामिनः नाम गुहः इति अस्ति। गुहायां विद्यमानः हृदय कुहरे विद्यमानः सः गुहायां स्थितम्। अत्र भाष्ये शंकराचार्यः वदति तत्र उपलभ्यमानत्वात्। बहु जागरूकतया सः पदप्रयोगं करोति। किमर्थं सः हृदये विद्यमानः इत्युक्ते तत्रैव सः उपलभ्यते।
अन्यत्र गत्वा पश्यति चेत् भवान् प्राप्तुं न शक्नोति. That is the visiting place. There where you can meet him, where you can encounter him. तस्य अनुभूतिं वयं तत्र कर्तुं शक्नुमः. अतः गुहायां स्थितं तत्र उपलभ्यमानत्वात्. तत्र सः उपलभ्यः, नित्यं तस्य अनुभवः अस्ति. सर्वम् आत्मवेव, आत्मस्वरूपमेव इति भवतु, किन्तु अत्र साक्षात्कारः अत्रैव कर्तुं शक्यते. अन्यत्र साक्षात्कारं कर्तुं न शक्यते. आत्मनि ज्ञाते, स्वस्मिन् ज्ञाते, हृदये ज्ञाते एतत् सर्वम् उपलभ्यते. अन्तः ज्ञाते, बहिः उपलभ्यते इति विना सर्वत्र अन्विष्य वयं प्राप्तुं न शक्नुमः. प्रथमं कुत्र द्रष्टव्यं? प्रथमम् अन्तः एव द्रष्टव्यम्. स्वस्मिन् ईश्वर तत्त्वे ज्ञाते अन्यत्र सर्वत्र दृश्यते. स्वस्मिन् दर्शनं विना अन्यत्र न दृश्यते. अन्यत्र न दृश्यते इत्युक्ते आत्मा, भगवान्, ईश्वरः इति पदमेव अवशिष्टं भवति. अतः गुहाहितं, गुहायां विद्यमानं ज्ञात्वा, हृदय गुहायां विद्यमानम् अवगत्य वयं ज्ञातुं शक्नुमः. तस्य एकम् उदाहरणमेव सुषुप्तिस्थितिः. यस्यां स्थितौ वयं तिसृभ्यः चतसृभ्यः घण्टाभ्यः पूर्वम् आस्म, सा डीप स्लीप स्थितिः. तत्र अस्माकं मनः कुत्र आसीत्? अस्यां गुहायामेव आसीत्. एतां गुहां प्रति प्रविष्टम् आसीत्. इन्द्रियाणि, मनः, विचारः, अहम् इति वृत्तिः, अभिमानः, प्रपञ्चः कुत्र गत्वा लयं प्राप्नोति? गुहा इति उच्यमाने स्थाने लयं प्राप्नोति. तां गुहामेव सर्वे प्रविशन्ति. गुहायां कः अस्ति? गुहायां ईश्वरः अस्ति. अन्तर्यामी देवः अस्ति. तस्मिन् अन्तर्यामिनि देवे एव सुषुप्तौ वयं सर्वे ब्रह्मलीनाः भवामः. महान् विषयः सः. शङ्करः अत्र बहु विस्तरेण भाष्यं करोति. विचारं कृत्वा कृत्वा केचन वदन्ति सुषुप्तिस्थितौ अज्ञानम् अस्ति इति. केचन आवरणम् अस्ति इति वदन्ति. केचन आवरणं नास्ति इति वदन्ति. अत्र स्टैंड पॉइंट द्वयमस्ति. बहिस्तात् पश्यति चेत् आवरणम् अस्ति, किन्तु सुषुप्ति स्थितितः एव पश्यति चेत् तत्र आवरणं नास्ति, किमपि नास्ति. जाग्रतः पश्यति चेत् आवरणं, सुषुप्तितः पश्यति चेत् तत्र किमस्ति? तस्यां स्थितौ किम् आसीत्? तत् तद्रूपेण आसीत् इत्येव वक्तुं शक्यते. अन्यत् किमपि वक्तुं न शक्यते. तत्र अज्ञानम् आसीत्, अज्ञानं किमपि न आसीत्. सुषुप्तौ ज्ञानस्य आवश्यकतापि नास्ति. वयं सर्वे स्वस्थाः भवामः. यां स्थितिं प्राप्तुं वयं एसी स्थापयामः. कदाचित् केचन जनाः ट्राङ्क्युलैसर् स्वीकुर्वन्ति. उत्तमकल्पान् सर्वं निर्माय किमपि ज्ञातव्यं नास्ति. इदानीम् इतः परं किमपि ज्ञातव्यं नास्ति इत्युक्ते वयम् एकां स्थितिमेव प्राप्तुम् इच्छामः, निद्रास्थितिः. वर्गेपि एवमेव भवति किल. यदा किमपि वदामः न अवगच्छन्ति चेत् एकां स्थितिं सर्वे प्राप्नुवन्ति, निद्रास्थितिं प्राप्नुवन्ति. किमर्थं? डोर् क्लोस्. तत्र किमपि ज्ञातव्यम् इति नास्ति. तत्र किमपि ज्ञानमेव नास्ति. कारणं तत् स्वयमेव पूर्णमस्ति. ज्ञानस्वरूपमेव ब्रह्मलीनमेव तत्र अस्ति इत्यतः वयं किन्तु वदामः किमपि न ज्ञायते इति वयं वदामः. अतः तस्यां दशायाम् अस्माकं ज्ञानस्यापि आवश्यकता नास्ति. संसारः नास्ति, दुःखं नास्ति. संसारः कुत्र? जाग्रदवस्थायामेव. यदा वयं जागृताः भवामः तदा एव संसारः, तदा एव दुःखम्. अतः जाग्रदवस्थायां विचारं कृत्वा
एतस्य आवरणस्य निष्कासनं कृत्वा तस्याम् अवस्थायाम् अवस्थातव्यम् इति स्थितिः भवति। बहिस्तात् पश्यति चेत् आवरणम्, अतः गुहायां विद्यमानं तत् वस्तु। प्रतिदिनं गुहां प्रविश्य वयं पश्यामः। सुषुप्ति स्थिति विषये श्रुतिः वदति यत्र न कञ्चन कामं कामयते न कञ्चन स्वप्नं पश्यति तत् सुषुप्तम्। सुषुप्ति इत्युक्ते किं? निद्रा इत्युक्ते किं? यत्र न कञ्चन कामं कामयते, कापि इच्छा नास्ति, न कञ्चन स्वप्नं पश्यति, स्वप्नमपि वयं न पश्यामः। उत्तम निद्रायां स्वप्नः न, ततः बहिरागमन समये लेयर वाइज वयम् आगच्छामः। अतः महापुरुषाः निद्रां कृत्वा उत्तिष्ठन्ति चेत्, काञ्ची परमाचार्याः सर्वं निद्रां कृत्वा आगच्छन्ति चेत् तेभ्यः कर्पूर आरतिं दर्शयन्ति। कारणं ते ब्रह्मलीनाः भूत्वा आगच्छन्ति। शिशून् पश्यामः, ते यदा निद्रातः बहिरागच्छन्ति तेषां मुखं सूर्यवत् प्रकाशते। वयं सर्वे निद्रातः बहिरागच्छामः चेत् अस्माकं मुखं केनापि द्रष्टुं न शक्यते। कारणं निद्रां न कुर्मः, कोलाहलं कुर्मः। बहवः जनाः निद्रां न कुर्वन्ति, विचारान् कुर्वन्तः कथञ्चित् समययापनं कृत्वा बहिरागच्छन्ति। ब्रह्मसम्पन्नाः भूत्वा महापुरुषाः ततः बहिरागच्छन्ति। यत्र न कञ्चन स्वप्नं पश्यति, स्वप्नमपि न पश्यति, तत् सुषुप्तम्। सुषुप्तस्थान एकीभूतः प्रज्ञान घन एव हि आनंदमयो आनंदभुक् चेतो मुखस्तृतीयः पादः इत्युक्त्वा श्रुतिः किं वदति इत्युक्ते एषः सर्वेश्वरः, एषः सर्वज्ञः, एषोऽन्तर्यामी, एष योनिः सर्वस्य प्रभवाप्ययौ हि भूतानाम्। एषः सर्वेश्वरः अस्ति, सः सर्वज्ञः अस्ति, एषः अन्तर्यामी अस्ति, सर्वस्य उदयास्तम स्थानेपि अस्ति। इत्युक्ते सर्वे ब्रह्मलीनाः भूत्वैव बहिरागच्छामः, ब्रह्म एव भवामः, तत्रैव उदयं प्राप्नुमः, तत्रैव स्थितिं प्राप्नुमः, तत्रैव लयं प्राप्नुमः। बहिः अन्यद्रूपेण भासते। अतः तां हृदय गुहां वयं कॉन्शियसली प्रविशामः। अतएव त्रिमूलर् वदति तूङ्गिक् कण्डाल् शिवलोकमुं तन्नुल्ले, तूङ्गिक् कण्डाल् शिवलोकमुं तन्नुल्ले। निद्रां करोति चेत् द्रष्टुं न शक्नोति, पश्यन् अस्ति चेत् निद्रां न कर्तुं शक्नोति। अतः सः वदति निद्रां कृत्वा पश्यतु इति। निद्रां कृत्वा पश्यति चेत् भवान् शिवलोकं द्रष्टुं शक्नोति। पश्यन्तः एव ज्ञानिनः निद्रां कुर्वन्ति, ज्ञानेन प्रवेशं करोति, बोधेन प्रवेशं करोति। तदेव सुम्मा इरुत्तल्, सुम्मा इरु इत्यस्य अर्थः बोधसहिततया प्रविशति, स्वस्थितौ भूत्वा तां हृदय गुहां श्रद्दधानः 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 एव श्रद्धाशक्तिम् अंतर्मुखां कृत्वा सत्तामात्रतया केवल सत्तारूपेण विद्यमानं वस्तु ज्ञप्तिं केवल अवबोधरूपेण अवस्थानं तदेव गुहाहितम्। गुहाहितम् इति शब्दस्य अर्थः एषः। गह्वरेष्ठम्, गह्वरे स्थितं गह्वरेष्ठम्। बन्धुजनाये स्थिता गह्वरे इति वयमपि गीतं गायामः। गह्वरम् इत्युक्ते एकरीत्या अवकराणाम् एकस्थानम् इति अर्थः। अत्रापि अवकराः एव सन्ति, अवकराणां मध्ये स्थितः अस्ति भगवान्। कुत्रचित् कार्पोरेशन् मध्ये मन्दिरनिर्माणं करणीयं चेत् कुत्र मन्दिरनिर्माणं कुर्वन्ति इत्युक्ते कुत्रापि स्थलं न लब्धं, तत्र कोऽपि कमिश्नर् अस्ति चेत् अनुकूलः, सः वदति अत्र एकम् अवकराणां स्थानमस्ति, तत् स्थानं गत्वा तत्र एकलघु विनायकस्य मूर्तिं प्रतिष्ठापयतु। यदा मन्दं प्रतिष्ठापयति मन्दं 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 तस्य वर्धनं भवति। तदनन्तरं
एक टिन् शीट् एव स्थापयति, अनन्तरं पश्यामः चेत् एक मन्दिरमेव आगच्छति, अनन्तरम् अवकराः ततः दूरं गच्छन्ति, पुनः केऽपि अवकरान् तत्र न क्षिपन्ति। तथा अस्माकं मनः, इन्द्रियाणि, विचारः इति अवकराणां मध्ये एतत् रत्नम् अन्तः गह्वरे बहुविध अनर्थ संकटे बहुविध दोषाणां मध्ये, म्युनिसिपालिटी वेस्ट मध्ये इव विपरीत ज्ञानानां मध्ये, बहुविध संशयानां मध्ये, बहुविध संभ्रमाणां मध्ये तिष्ठति गह्वरेष्ठम्। यतः एवं गूढम् अनुप्रविष्टः गुहाहितश्च अतः गह्वरेष्ठः अतः दुर्दर्शः। अतएव सः गूढः गुहाहितः, गह्वरेष्ठः इत्यतः सः दर्शनाय दुर्लभः इति भाति। सः पुराणः, तत् पुरातनं वस्तु, अधुनापि नवं, तदेव पुराणम् इति शब्दस्य व्याख्यानं कुर्वन्ति। पुरातनं चेदपि अतीव नवीनम् इव भासते। मुन्नै पழம்பொருளுக்கும் मुन्नै पழம்பொருளே इति तिरुवाचकं मध्ये पश्यति चेत् सर्वे उपनिषद् विचाराः एव तत्र सन्ति। तत्र एकमेकं शब्दं वयं स्वीकृत्य पश्यामः चेत् अत्र उपनिषद् अस्ति। पुरातनादपि पुरातनं, नूतनादपि नूतनं। तद् वस्तु कथं ज्ञातव्यम्? अध्यात्मयोगाधिगमेन। अध्यात्मयोगः इत्युक्ते किम्? अत्र भाष्ये वदति, विषयेभ्यः प्रतिनिवृत्य चेतसः आत्मनि समाधानम् अध्यात्मयोगः। सम्यक् हृदये निधातव्यम्। यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशं नयेत्। आत्मनि स्वरूपे हृदये पुनः प्रतिष्ठापनीयम्। तस्य अभ्यासः करणीयः। विषयेभ्यः प्रतिनिवृत्य, विषयेभ्यः अस्माकम् इन्द्रियाणि गच्छन्ति, तानि इन्द्रियाणि प्रतिनिवृत्य चेतसः मनसि आत्मनि समाधानम् कथं कर्तुं शक्यते? विवेकेन, वैराग्येण, विचाराणाम् अथवा तेषु विषयेषु विद्यमानानां दुःखानां प्रदर्शनद्वारा वा साध्यम्। अथवा एवमपि यदि साध्यं विचारं कर्तुं शक्नुमः चेत्, साक्षादेव विचारं कुर्मः चेत् एतत् सर्वं कस्य भवति? अहम् इति स्वरूपं किम्? अहम् इति वक्ता कः इति साक्षात् स्वरूपम् उपसर्प्य तत्र प्राप्य कस्मै एते विचाराः विषयाः भवन्ति? मम भवन्ति। मम अहम् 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 इति एषा अहं वृत्तिः प्रबलरूपेण कुतः आगच्छति? तस्य स्वरूपं किम्? तत् स्पन्दनं, तुडिप् किम् अस्ति इति श्रद्धां कुर्मः चेत् एषा अहं वृत्तिः यत्र उदेति तत्रैव लयं प्राप्नोति। उदिक्कुम् இடத்தில் ஒடுங்கி இருத்தல் इति वदति। एषा एव शरणागतिः। गुरोः सम्मुखे आगमने हृदये एषा एव प्रक्रिया चलति। स्वस्य स्थाने स्वयमेव तत् भवति। एषा अहं वृत्तिः यत्र उदेति तत्र लयं प्राप्नोति। एतत् वयं कान्शियस्लि ज्ञात्वा कुर्मः। शरणागति समयेपि ज्ञातव्यं। जानाति चेत् शरणागतिः भवति। लय समये तद्वस्तु अहमेव इति ज्ञानं भवेत्। नो चेत् निद्रा इव प्रतिदिनं लयः भवति, किन्तु वयं न जानीमः। केचन जानन्ति, किन्तु सा विश्रान्तिः न प्राप्यते इत्यतः स्वस्थता न भवति। अतः ज्ञात्वा लयं प्राप्नुमः अथवा लयं प्राप्य जानीमः। एतद् उभयं करणीयं। यः जानाति
सः लयं प्राप्नुयात्, यः लयं प्राप्नोति सः जानीयात्। अध्यात्मयोगे विश्रान्तिम्, अध्यात्मयोगम् इत्युक्ते तत्र विश्रान्तिं प्रति आनीय चित्तं विषयेभ्यः प्रतिसंहृत्य चेतसः आत्मनि समाधानम् अध्यात्मयोगः। योगश्च अत्र अध्यात्मयोगः इति नाम। पतञ्जलिः योगः चित्तवृत्तिनिरोधः इति प्रथमं सूत्रं वदति, अनन्तरं तत्र न स्थगितवान्, द्वितीये सूत्रे वदति तदा द्रष्टुः स्वरूपे अवस्थानम् इत्यपि वदति। योग इत्युक्ते किं? द्रष्टा यदा स्वरूपे स्वस्मिन् तिष्ठति स एव योगः। தானா இருத்தலே தன்னை அறிதலாம் தான் இரண்டு அற்றதால் தன்மய நிஷ்டை இது. தானா இருத்தலே ஆத்ம சம்ஸ்திதி, தன்னை அறிதலாம் ஸ்வாத்ம தர்சனம், தான் இரண்டு அற்றதால் ஆத்ம நிர்த்வயாத் தன்மய நிஷ்டை இது. ஆத்மனிஷ்டதா, ஆத்மனி அவஸ்தானம் ஸ்வரூபே அவஸ்தானம் इत्युक्ते किं? केचन पृच्छन्ति वयं स्वरूपे एव स्मः खलु इत्युक्ते तस्य संज्ञानमेव, तस्य अवबोधः एव, तस्य अवगतिः एव, तत्र अवगतिः भवेत्। अहं ज्ञप्तिमात्रस्वरूपः अहं तदेव इति केनापि अबाधितस्थितिं योगः इति वदन्ति। सः योगः कथं भवति इत्युक्ते अस्माकं भाग्यमस्ति चेत् श्रवणसमये एव भवति। अस्माकं भाग्यं भवति चेत् एतत् श्रवणसमये एव एतत् सम्भवति। डैरेक्ट् वे एतत् प्राप्ति अनन्तरं एतद्वै तत् इति ज्ञातव्यम्। तद् एकक्षणं यावत् लब्धं चेदपि, एककोटिरूप्यकाणि इत्युक्ते किम्? एकैकं रूप्यकं योजयित्वा एव खलु वयम् एककोटिरूप्यकाणि इति कुर्मः। एकं नाणकं योजयित्वा यथा एककोटिरूप्यकाणि कुर्मः, एवं कदाचित् एकक्षण विश्रान्तिः अपि अखण्ड सहज निर्विकल्प स्थितेः अंशः एव इति वयं जानीमः। तत् प्राप्तं तत् नष्टं न करणीयं। चिन्तामणिं प्राप्य अपि एकः एषः चिन्तामणि भवितुं न अर्हति इति क्षिप्तवान् इति, अतः तत् रत्नं नष्टम् अभवत्। एवम् अस्माभिः प्राप्यमाणस्य लघुतमस्य अनुभवस्यापि उपेक्षा न करणीया। वास्तविकतया महापुरुषाः कथं पूर्णाः जाताः इत्युक्ते ते यद् ज्ञानं प्राप्तवन्तः तस्य ज्ञानस्य महिमानम् अवगत्य तत्र भक्तिं कृतवन्तः। बहवः तस्य वैभवम् अज्ञात्वा उपेक्षन्ते। तं वैभवं ज्ञात्वा मया एतत् प्राप्तं खलु, मया एतत् रत्नं प्राप्तं खलु इति द्रवीभूताः भूत्वा ते पूर्णस्थितिं प्राप्नुवन्ति। तद्बुद्धयः, तदात्मानः, तन्निष्ठाः, तत्परायणाः गच्छन्ति अपुनरावृत्तिं ज्ञान निर्धूत कल्मषाः इति भगवान् गीतायां वदति। तद्बुद्धयः, तेषां बुद्धौ अन्यत् किमपि नास्ति, तदात्मानः, तदेकचित्ताः, तन्निष्ठाः, तेषां निष्ठा सम्पूर्णतया तत्रैव तिष्ठति। तत्परायणाः, तदेव परमम् अयनं, तदेव परागतिः, मम जीवनस्य लक्ष्यः जनाः गच्छन्ति कुत्र? अपुनरावृत्तिं। पुनरावर्तनं तेषां न भवति। एतत् संसारचक्रम् इति यद् चक्रम् अस्ति तस्मिन् चक्रे ते पुनः बद्धाः अभूत्वा ते गच्छन्ति। किं कृत्वा गच्छन्ति? ज्ञान निर्धूत कल्मषाः। ज्ञानेन कल्मषाः सर्वे निर्धूताः। निर्धूननम् इत्युक्ते वयं वस्त्रप्रक्षालनानन्तरं आतपे प्रसारणात् पूर्वं किं कुर्मः? निर्धूननम्, अवधूननं कुर्मः।
उदर्दल यः अवधूननं कृतवान् सः एव अवधूतः अवधूतः इत्युक्ते केवलं कौपीनधारी पुरुषः अवधूतः न युतक ऊरुकधारी अपि अवधूतः भवितुम् अर्हति निर्धूलिपड उदरि इति तायुमानवर् वदति यः अन्तः विद्यमानम् अज्ञानम् अवधूय गच्छति आङ्कारमुळयै एट्टि तायुमानवर् गीतं वदति गुरुं दृष्ट्वा मम गुरुः मां ज्ञानमत्तगजः इव वर्धितवान् यः मत्तगजः मदोन्मत्तः गजः अस्ति सः यदा मदं प्राप्नोति तदा यया शृङ्खलया सः बद्धः भवति तां शृङ्खलां छित्त्वा भित्त्वा सः स्वबन्धनात् सर्वं निरस्य निर्धूलिपड उदरि ஆங்காரமுளையை எட்டி என்னை ஒரு ஞான மத்த கஜம் என வளர்த்தாய் இது விஷயேभ्यः பிரதிசம்ஹிருத்ய स्वरूपे अवस्थानाय स्वस्मिन् स्थापयित्वा अवस्थानाय एष एव आत्मविचारः इति नाम आत्मविचारः एव अध्यात्मयोगः अध्यात्मयोगः नाम किम् आत्मविचारः स्वात्मविचारः एव श्रुतिः वदति विषयेभ्यः परावर्त्य आत्मनि स्थापनीयम् तत् कथं करणीयम् श्रद्धाम् अंतर्मुखां कृत्वा पश्यामः चेत् किं दृश्यते मनः एव दृश्यते अतः प्रथमं किं करणीयम् एतत् मनः गृहीतव्यम् एतत् मनः सिम्प्लिफै कृत्वा ददाति मनः इत्युक्ते किं वस्तुतः मनः इत्युक्ते किम् अहं वृत्तिरेव मनः विचाराः एव मनः याविलुम நான் எனும் எண்ணமே மூலமாம் யானே மனம் எனல் सर्वान् विचारानेव वयं मनः इति वदामः तस्मिन् मनसि अहम् इति चिन्तनमेव मूलं चिन्तनं वस्तुतः प्रथमं तदेव आगच्छति तदेव अन्ततो गत्वा अस्ति निद्रातः अपि यदा वयम् उत्तिष्ठामः प्रथमं किम् आगच्छति अहम् अनन्तरम् अहमत्र अस्मि अनन्तरं त्वं सः अन्यत् सर्वं प्रपञ्च लोक सर्वम् अनन्तरम् आगच्छति प्रथमम् आगच्छति एषा अहम् इति एषा वृत्तिः एतदेकवारम् अवलोकनीयम् यदा वयम् उत्तिष्ठामः प्रातःकाले एवमेव उत्थो दन्तधावनाय न तस्मात् पूर्वम् एकवारं क्षणं यावत् विचारयामः एतत् अहम् इति वृत्तिः एतदेव आत्मविचारः नाम वृत्तिः एतत् चिन्तनं यदा उदेति तदा स्वयमेव अन्ये सर्वे विचाराः पृष्ठतः उदयं प्राप्नुवन्ति एक्चुअली वेदान्ते कानिचित् पदानि वदन्ति अध्यासः अध्यारोपः इति सर्वं खलु अध्यासः इत्युक्ते सरलतया वक्तव्यं चेत् मनः एव अध्यासः सर्वेषाम् अध्यासानां प्रभावः इम्पाक्ट् मनसि भवति मनसि उदिते अध्यासः भवति मनसि लीने अध्यासः गतः यत्र न अध्यासः तत्र न व्यवहारः यथा सुषुप्तौ इत्येव तत्र हेतुं दर्शयन्ति यथा निद्रा समये व्यवहारः कोऽपि नास्ति किमर्थं तत्र अध्यासः नास्ति मनः अस्ति चेत् अध्यासः अस्ति नो चेत् अध्यासः अध्यासः इत्युक्ते अध्यारोपितं कार्यं मनः सुषुप्तौ लीनम् अभवत् एवमेव कान्शियस्लि बोधपूर्वकतया हृदये संयमनस्य नाम योगः एषः श्लोकः बहुमुख्य श्लोकः इति कारणेन किञ्चित् विस्तरेण उच्यते प्रकृत्या केचन जनाः पृच्छन्ति नेचुरलि किल भवितव्यं सर्वं कार्यं स्वाभाविकतया किल भवितव्यम् इत्युक्ते नेचुरलि अस्ति चेत् तत् नेचर् कार्यम् अस्माकं न यत् प्रकृतेः अस्ति तत् वस्तु भवान् प्राप्तुं न शक्नोति भवान् वृष्टिम् आनेतुं किमपि किमपि करोतु वरुणजपं करोतु वृक्षारोपणं करोतु वर्षासमये एव वृष्टिः भवति आतपकाले एव आतपः भवति
रात्रिकाले एव रात्रिः भवति, एतत् सर्वं प्रकृतेः अंशः अस्ति। एवम् एतां निद्रामपि नेचर् ददाति, तद् भवदीयं कदापि न भवति। नेचर् ददाति, नेचर् एव स्वीकरोति, अन्तः गत्वा लाक् करोति, पुनः तद् लाक् उद्घाट्य भवन्तं बहिः प्रेषयति। वयं सर्वे प्रकृतेः दासाः, अतः नेचुरल् इति एकं कार्यम् अस्माकं प्रयोजनाय न भवति। वस्तुतः आत्मविचारः, सेल्फ् रियलैसेशन् एकं नेचुरल् कार्यं न, तत् कान्शियस् कार्यमस्ति। नेचुरल् शब्दस्य आपोसिट् अस्ति अन्नेचुरल्, किन्तु कान्शियस् इत्युक्ते तत् अन्नेचुरल् न, इट् इस् कान्शियस्। नेचुरल् अस्ति चेत् तत् गच्छति, तत् न तिष्ठति। यदा वयं श्वासोच्छ्वासं कुर्मः, स्वाभाविकतया श्वासोच्छ्वासं कुर्मः चेत् अस्माकं स्वास्थ्यम्, अस्माकम् आरोग्यं न भवति। भवान् आरोग्यसम्पन्नः कदा भवति? यदा भवान् प्राणायामं करोति तदा भवति। प्राणायामः नाम कः? प्राणेषु अस्माकम् अवधानम्, अस्माकं श्रद्धा यदा कान्शियस् तत्र गच्छति तदा the thing which is natural will not be eternal, permanent न भवन्ति। इदानीं वयम् आपणं गच्छामः, शाकानि क्रीणीमः, किञ्चित् कालानन्तरं भवान् फ्रिड्ज् मध्ये अपि स्थापयतु, किञ्चित् कालानन्तरं शाकानि नष्टानि भवन्ति। कदाचित् किमपि तत्र पेस्टिसैड् औषधं सर्वं स्थापयन्ति चेत् किञ्चित् कालं तिष्ठेत्, किन्तु तत् नश्यति एव। इदानीं नूतनतया आगच्छति, आर्गानिक् अस्ति एतत् इत्यपि वदन्ति। अतः कान्शियस् अस्ति चेदेव एतत् सर्वं तिष्ठति। अतः कान्शियस्लि अस्माकं चित्तं विड्रा कृत्वा विचारतरङ्गाणाम् अनुत्थानसमये, अहम् इति विचारे अनुदिते समये तत् हृदयम् इति स्थानं। तत् स्थानं किं? यत्र अभिमाननिर्वापणं भवति तत् स्थानं। यु ब्लो इट् औट्। वयमपि वदामः निर्वाणषट्कम् इति वदामः। यत्र एतत् सर्वं निर्विण्णं भवति, निर्वापितं भवति, तद् स्थानं वयम् एक्चुअली कान्शियस्ली कुर्मः। अहम् इति यत्र उदेति, अहम् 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 एषः विचारः चलति, एतत् कृत्वा पश्यामः चेत् अभिमानः कः, अहङ्कारः कः इति ज्ञायते। एतदेव केन्द्रं, सेण्टर्। एवं साधनायां कन्फ्यूषन् एव नास्ति। एक्चुअली अन्यत् किमपि बहिस्तात् आनेतव्यम् इति नास्ति। एतत् वयं निरन्तरम् अन्तः जपं कुर्वन्तः एव स्मः। मम कार्यं, मम कष्टम् आगतं, एषा वृत्तिः बलवद्रूपेण जायते। अहम् एतत् सर्वं न अवगच्छामि, अहम् एतत् न अङ्गीकर्तुं शक्नोमि। एतत् सर्वं कः वदति? एषा अहं वृत्तिः कस्य भवति? प्रसङ्गवशात् वदामि, अस्माकमपि कार्यकर्तृषु केषाञ्चित् ऐडेण्टिटि क्रैसिस् भवति। तत् तेषां व्यवहारे, कथने, प्रतिक्रियायां सम्यक् ज्ञायते। तस्य एक लक्षणं किम् इत्युक्ते, वाट्साप् ग्रूप् मध्ये किमपि लिखति, रेस्पाण्ड् करोति। वस्तुतः वाट्साप् ग्रूप् मध्ये न करणीयम् इति एकं कार्यं रेस्पान्स् एव, रेस्पाण्ड् न करणीयम्, अथवा लेखनं करोति। केषाञ्चित् एवमपि भवति, मां कोऽपि पश्यतु, मां कोऽपि किमपि पृच्छतु, न्यूनातिन्यूनं मम तर्जनं वा करोतु, मम वा तर्जनं करोतु, मम सम्बन्धी किमपि किमपि तत्र भवेत् इति अन्तः आगच्छति खलु। यद् पॉलिटिकल जनानां श्वासोच्छ्वासः इव अस्ति, तेषाम् उपरि कैमरा न तिष्ठति चेत् ते श्वासं कर्तुं न शक्नुवन्ति। पत्रिका वा, जगत् वा, प्रपञ्चः वा, टीवी वा, सर्वमपि तेषाम् उपरि फोकस् कुर्वत् अस्ति चेत् ते प्रसन्नाः, सन्तुष्टाः भवन्ति। अतः एतत् अहं कुतः आगच्छति? हृदये एतत् स्पन्दनमेव अस्ति इति अवलोकमानाः भवामः चेत् सा वृत्तिः यस्मात् उद्गमस्थानात् उदेति तत्र लयं प्राप्नोति। अतः लयपर्यन्तं विचारः करणीयः। विद्यारण्यस्वामिनः पञ्चदश्यां सर्वम् उक्त्वा अन्ते वदन्ति,
अहं वृत्ति विस्मरणम् इति वदति, चर्चां करोति। तदेक स्पेशल साधना इव करणीयम्। अस्य विश्रान्ति प्राप्त्यै एतस्य विस्मरणं करणीयम्। तदेकं स्मरणं किल, अहम् अहम् एक स्मृतिः, कान्शियस्लि अहम् इति यत्र उदेति इति विचारे एषः अहङ्कारः अभिमानः स्वस्थाने मूले हृदये बोधस्थाने लयं प्राप्नोति। सः बोधः एव आत्मनः स्वरूपम् इत्यतः अधिगमः अध्यात्मयोगा अधिगमेन इति अस्मिन् श्लोके अधिगमः प्राप्तिः स्वरूप प्राप्तिः। अधिगमनम् इत्युक्ते प्राप्तिः ज्ञानम्। देवं वयं जानीमः, तेन देवम् आत्मानं मत्वा धीरः हर्षशोकौ जहाति। उत्कर्ष अपकर्षयोः अभावात् जहाति। एवं यस्य अस्ति तस्य उत्कर्षः अपि नास्ति, अपकर्षः अपि नास्ति। तत्र किमपि योजयितुमपि न शक्यते, तस्य किमपि निष्कासयितुमपि न शक्यते। कारणं किं? मम शोकः, अहं कः? अत्र अहमेव नास्ति। तत्र अहं कः? तत्र अहमेव नास्ति। यत्र अहम् अस्ति तत्र किम् अस्ति? अखण्डरूपेण वदति सत्ताचित् सुखरूपमस्ति सततं नाहं न च त्वं मृषा नेदं वापि जगत् प्रदृष्टमखिलं नास्तीति जानीहि भोः। शङ्करः वदति यत् प्रोक्तं करुणावशात् त्वयि मया तत् सत्यम् एतत् स्फुटं श्रद्धत्स्वानघ शुद्ध बुद्धिरसि चेत् मात्रास्तु ते संशयाः। हे अनघ, हे अपाप, हे वत्स, श्रद्धत्स्व, श्रद्धया शृणोतु। सत्ताचित् सुखरूपमस्ति सततं नाहं न च त्वम् एतत् सर्वं मृषा, अहं त्वम् इति सर्वं मृषा एव। सत्ताचित् सुखम् इति तत् सच्चिदानन्द वस्तु आत्मा एव प्रकाशते। सः बोधः एव भवतः स्वरूपं, सा सत्ता एव भवतः स्वरूपं। तस्मात् बोधात् भवान् दूरम् अगत्वा तिष्ठति चेत् हर्षशोकौ जहाति। यः आत्मानं जानाति सः सुख दुःखेभ्यः हर्षशोकेभ्यः बहिरागच्छति। अध्यात्मयोगाधिगमेन हर्षशोकौ त्यक्त्वा एषः आत्मसंस्थितः भवति। इत्युक्त्वा यमः वदति यन्मया उच्यते तद् सम्यक् परिशील्य विशकलनं कृत्वा सूक्ष्मतया धर्मं ज्ञात्वा यः स्वीकरोति सः रक्षितः। प्रायेण एतद् अस्माकम् उपनिषदः मूलमन्त्रः स्यात्। मूलमन्त्रः अस्ति। एतादृश गूढतया आत्मस्वरूपस्य विवरणं नचिकेतसं प्रति यमः बोधयन् अस्ति। एकः बालकः एतावत् ग्रहीतुं कथं सामर्थ्यं प्राप्तवान्? एतावत् वार्धकेपि केचन जनाः पृच्छन्ति, अहं किमपि न अवगच्छामि। एतं विचारं नचिकेताः ज्ञातवान् इत्युक्ते कीदृशी बुद्धिः तस्य। वैशारदी सा अतीव विशुद्धचित्ता इति वदति। तादृश विशुद्धिं प्राप्य, चित्तशुद्धिं प्राप्य सः शृणोति। अतः तत् ज्ञानं तस्य अन्तः गच्छति। एतद् यः महारहस्यं प्राप्तवान् सः निधिं प्राप्तवान् इति यमः अस्मिन् श्लोके वर्णयति। तदुक्त्वा अग्रिमश्लोकं वदति, अग्रिममन्त्रं वदति। एतत् श्रुत्वा सम्परिगृह्य मर्त्यः प्रवृह्य धर्म्यम् अणुमेतमाप्य समोदते मोदनीयं हि लब्ध्वा विवृतं सद्म नचिकेतसं मन्ये। यमः वदति हे नचिकेतः विवृतं सद्म, एतद् मुक्तिद्वारम् उद्घाटितमस्ति। तत् सौधम्
परव्योमसौधम् उद्घाटितमस्ति। एतत् श्रुत्वा, अस्मिन् श्लोके अस्ति आरम्भे शब्दद्वयम्, एतत् श्रुत्वा मर्त्यः, मर्त्यः मनुष्यः, सम्परिगृह्य सम्यक् गृहीत्वा, एतदात्मतत्त्वं यदहं वक्ष्यामि तत् श्रुत्वा आचार्य सकाशात् सम्परिगृह्य सम्यक् आत्मभावेन गृहीत्वा, तत् सब्जेक्ट् इव नोट्स् लिखित्वा स्वीकरोमि इति केचन जनाः वदन्ति। केचन जनाः वदन्ति नोट्स् लिखित्वा स्वीकरोमि चेत् किं भवति? नोट्स् लिखित्वा स्वीकरोति चेत् यू विल् लूस् इट्। केचन पृच्छन्ति लिखित्वा स्वीकरणे कः दोषः? लिखित्वा स्वीकरोति चेत् एतत् न लभ्यते, तत् गच्छति। आत्मभावेन परिगृह्य, तत्र एकमेव परिग्रहणं। गुरुः यदा वदति एतदेव आत्मस्वरूपं, तद्विना दिस् इस् आत्मन्, दिस् इस् सेल्फ्, दिस् इस् ब्रह्मन् इति सर्वं लिखित्वा हस्ते स्थापयितुं शक्यते। लेखनकार्यस्य प्रारम्भं वयं विद्यालयतः कृतवन्तः किल, इदानीमपि वयं लिखन्तः एव स्मः, तद् न समाप्तं भवति। एतत् लेखनं मात्रं न, अस्माकं शिरोलेखनमपि मार्जनीयं खलु, शिरोलेखनमपि मार्जनीयम्। अतः एतेन लेखनेन प्रयोजनं नास्ति, आत्मभावेन परिगृह्य सोऽहमस्मि इति स्वीकरोतु इति यमः तं वदति। एतत् श्रुत्वा सम्परिगृह्य आचार्य सकाशात् उपादाय मर्त्यः, मरणधर्मा मनुष्यः, यस्य मरणं धर्मः, अतः भवान् मरणं प्राप्नोति एव इति मनुष्यं दृष्ट्वा यमः वदति, भवान् मरणधर्मा अस्ति, मनुष्यः आत्मभावेन परिगृह्य धर्म्यं, धर्मात् अनपेतं धर्म्यं, ज्ञान वैराग्य लक्षण निवृत्ति धर्म प्राप्यत्वात् धर्म्यम् अंगीकृत्य प्रवृह्य शरीरादेः पृथक्कृत्य, प्रवृह्य इत्युक्ते शरीरम् इन्द्रियं मनः इत्यादिभ्यः पृथक्कृत्य ज्ञात्वा एतत् सूक्ष्मम् अणुमेतम् इति वदति। सूक्ष्मरूपेण विद्यमानम् आत्मानम् आप्य ज्ञात्वा मोदते हि, रिजॉयसेस्, आनन्दम् अनुभवति। विनायकस्य हस्ते किम् अस्ति? मोदकम् अस्ति, कोळ्कटे अस्ति। विनायकं वदामः वयं मोदकहस्त इति वयं वदामः। मोदकं कथं भवति? बहिः लवणम्, अन्तः मधुरम्। अन्तः यत् मधुरम् अस्ति तस्य नाम किं वयं वदामः? पूर्णम्। पूर्णम् इति वयं कुर्मः। तत्र बालकाः खादन्ति, ज्येष्ठाः खादन्ति मोदकं, तयोः मध्ये भेदः कः? बालकाः कथं खादन्ति? एतत् सर्वं किमर्थं करोति? बोर् अनुभवन्ति, अतः शीघ्रं तत् लवणभागं निष्कास्य क्षिप्त्वा पूर्णमेव खादन्ति। बाल्येपि वयम् एवं कृतवन्तः। किन्तु ज्येष्ठाः किं कुर्वन्ति? तथा चेत् रुचिः न भवति इति लवणद्वारा मधुरं खादन्ति। अडल्टरेटेड् मधुरमेव खादितुं ज्येष्ठानां प्रीतिः। अतः मोदकमेव अस्माकं स्थितिं दर्शयति। अज्ञानेन पूर्णतां वयं कवर् कृत्वा स्थापयामः। स मोदते मोदनीयं हि लब्ध्वा, तं निधिं प्राप्य मोदनीयं लब्ध्वा सः मोदते। एवं विधं ब्रह्म सद्म त्वां प्रति अपावृत्तद्वारं मन्ये इत्युक्ते भवान् मोक्षार्थम् अर्हः। यमः अत्र सर्टिफिकेशन् कृतवान्, नचिकेतसः सर्टिफै करोति, भवान् एतत् मोक्षं प्राप्तुम् अर्हः जातः, त्वां मुक्तिं प्राप्तुम् अर्हः इति मन्ये इति। अतः एतत् तत्त्वं ज्ञात्वा अहं तदेव इति धृत्वा अवस्थानस्य नाम समाधिः। समाधिः इत्युक्ते गुरोः उपदेश समये सोऽहमस्मि इति प्रत्यभिज्ञा एव समाधिः। यदा गुरुः महावाक्यम् उपदिशति तदा வாக்கு இறந்து நிறைந்து நின்றதோர் வாக்கிய பொருள்
इति वदति। वाक् तत्र गत्वा इरन्द् लयं प्राप्य पूर्णतया तिष्ठति। किं तिष्ठति? वाक्यपोरुळ् लक्ष्यार्थभानमेव तत्र भवति। शब्दाः गताः, तत्र एसेन्स् अनुभूतिः एव तिष्ठति। तां संपरिगृह्य मोदते। यल्लब्धव्यं यल्लब्धम् इत्यतः आनन्दः अनुभूयते, तद् प्राप्य सः प्रकाशते, पूर्णः भवति। पूर्णतां प्राप्तुम्, आनन्दं प्राप्तुं यमः अत्र नचिकेतसः मार्गदर्शनं करोति। भवान् कथं पूर्णतां प्राप्तुं शक्नोति? अग्रिम श्लोकेष्वपि वदति, नायमात्मा प्रवचनेन लभ्यः। भवान् एतद् आत्मतत्त्वं प्रवचनेन ज्ञातुं न शक्नोति। एषा पूर्णता या अस्ति, एषा एव सर्वकर्मणां फलं, सर्व अनुष्ठानानाम् अवसानं एषा पूर्णता एव। अस्याः पूर्णतायाः प्राप्तिनिमित्तमेव सर्वाणि कर्माणि क्रियन्ते। पञ्चदशाध्यायस्य अन्तिममपि स एव श्लोकः अस्ति। अमृतत्वं प्राप्नोति कृतकृत्यश्च भारत इति पञ्चदशाध्याये गीतायां कृष्णः वदति। संसारवृक्षं कः यः ज्ञातवान् इत्युक्ते यः कृतकृत्यः भवति सः एव यस्तं वेद स वेदवित्। वेदवित् कः इत्युक्ते यः कृतकृत्यः अस्ति सः एव एतत् जानाति। भारत, अन्तिमपदमपि भारत एव। भासि निरतः अस्ति भवान्, अतः भवान् प्राप्तुम् अर्हः इति तत्र सः वदति। अतः एतां कृतकृत्यतां, एतां पूर्णतां प्राप्तुं भवान् अर्हः एव अस्ति इति अहं चिन्तयामि। एतत् गुरोः वाक्यं। गुरुः तद् द्रष्टुं शक्नोति, शिष्ये तां स्थितिं गुरुः द्रष्टुं शक्नोति। त्वाम् एतत् प्राप्तुम् अर्हं मन्ये। भवान् एतत् आत्मसाम्राज्यम्, आत्मज्ञानस्य साम्राज्यं प्राप्नोतु इति अहं धरामि। अहं निश्चयं कृतवान्, भवान् एतत् प्राप्तुम् अर्हः अस्ति, तद् भवान् प्राप्नोतु इति यमः तस्मै पुनः एकं मार्गं दर्शयति। तदा नचिकेताः अग्रिमम् एकं प्रश्नं पृच्छति। 14 श्लोकः। अन्यत्र धर्मात्, अन्यत्र अधर्मात्, अन्यत्र अस्मात् कृताकृतात्, अन्यत्र भूताच्च भव्याच्च यत्तत् पश्यसि तद्वद इति। अत्र अन्यत्र धर्मात्, अन्यत्र अधर्मात्, अन्यत्र अस्मात् कृताकृतात्, अन्यत्र भूताच्च भव्याच्च यत्तत् पश्यसि तत् वद। एकम् अग्रिम श्लोकेपि तद् वर्णयति। एकम् आश्रयम्, एकम् आलम्बनं सर्वे जनाः इच्छन्ति। अन्यत्र धर्मात् अस्मिन् श्लोके एतस्य विषयस्य वर्णनं करोति। अग्रिम श्लोके आलम्बन विषये सः वदति। किं भवता आलम्बनीयं, कस्य आश्रयः करणीयः? एतद् विज्ञानं यः प्राप्नोति सः पापं पुण्यं कृतम् अकृतं, धर्मः अधर्मः, भूतं भविष्यत् इति एतेभ्यः सर्वेभ्यः द्वन्द्वेभ्यः अतीतः भवति। एतच्च जानाति स एव वास्तविकतया जानाति। मनुष्यस्य स्वरूपं स्वतन्त्रता एव। नामरूप प्रपञ्चं यदा सः प्रविशति तदा सः बद्धः भूत्वा तत्रैव कष्टम् अनुभवति। एषः प्रपञ्चः एव मम इति यः अनुभवति तां कापि नियतिः बद्धुं न शक्नोति। वस्तुतः अन्यत्र धर्मात्, अन्यत्र अधर्मात्। धर्म अधर्म इति यत्र धर्मः भवति तत्र अधर्मः अपि भवति। यत्र पापविचारः अस्ति तत्र पुण्यविचारः अपि अस्ति। समानमेव, ऑपोजिट। अतः भवान् पापं त्यजतु, पुण्यमपि त्यजतु,
येन पुण्यं पापं त्यजति येन त्यजसि तत्यज तदपि त्यजतु इति उपदेशः। यम् अभिमानम् उपयुज्य भवान् पुण्यं पापं सर्वं चिन्तयति तद् उभयमपि भवान् त्यजतु। गुणदोष दृशिर्दोषः गुणस्तु उभयवर्जितः इति वदति। एषः गुणः एषः दोषः इति दृष्टि एव दोषः इति। उभयमपि पश्यति चेदपि भवतः मनसि कलङ्कः भवति। अतः भवान् गुणदर्शनमपि न दोषदर्शनमपि भवान् न करोतु इति तां स्थितिं वेदान्तः उपदिशति। अतः भवता कस्य आश्रयः करणीयः इति यमः अग्रिमश्लोके नचिकेतसं वर्णयति। भवता आश्रयणीयं वस्तु यदस्ति तस्य विषये अहं वदामि। एकवारम् एतं 14 श्लोकं वयं वदामः। अन्यत्र धर्मात् अन्यत्र अधर्मात् अन्यत्र अस्मात् कृताकृतात् अन्यत्र भूताच्च भव्याच्च यत् तत् पश्यसि तत् वद इति सः अत्र विवरणं करोति। अग्रिमम् एकं श्लोकम् उक्त्वा अत्र वयं स्थगयामः। विस्तरं वयम् अग्रे कुर्मः। सर्वे वेदाः यत् पदमामनन्ति तपांसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण ब्रवीमि ओमित्येतत्। सर्वे वेदाः यत् पदमामनन्ति तपांसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण ब्रवीमि ओम इत्येतत्। ओम इति प्रणव मंत्रस्य उपदेशं यमः नचिकेतसं प्रति करोति। भवता एतत् आलम्बनीयम्, एतदेव भवान् भवतः आश्रय रूपेण स्वीकरोतु इति यमः नचिकेतसं प्रति उपदिशति। तस्य विस्तरेण वयं विचारम् अग्रिमवर्गे करिष्यामः। ओम शांति शांति शांतिः। हरिः ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु।